हरिः ॐ सुमुखश्चैकदन्तस्य कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटेश्चैव विघ्नस्तस्य न जायते। शुक्लां वरधरं देवां शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। अभीप्सितार्थसिद्ध्यर्थं पूजितव्यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमाङ्गल्यमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरि नारायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदये स्थो भगवान् मङ्गलायतनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं च द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गृहयुगस्मरामि। लाभस्तेषां जयस्तेषां उत तेषां पराजयः येषामिन्देवरस्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयर्भूतिर्ध्रुवा नीतिर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषां तमजं नित्यं व्रजाम्यहं शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वराः देवादिसन्तु नः सिद्धिं ब्रह्मेशान जनार्दनाः। विश्वेशवं माधवं दुण्डिं दण्डपाणिं च भैरवं विश्वेशवं माधवं ढुण्ढिं दण्डपाणिं च भैरवं वन्दे काशीं गहां गंगां भवानी मणकर्णिकां। वक्रतुण्ड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकार्यार्थसिद्धये धर्मकामार्थसिद्धये गणेशाम्बिकाभ्यां नमः।